श्रीमद्गुरुं त्वम् अहं नमामि। योगीन्द्रमिदं भवरोगवैद्यं श्रीमद्गुरुं त्वम् अहं नमामि। नलिनीदलगाता जलमतितरलं तद्वज्जीवनम् अतिशयचपलं। नलिनीदलगाता जलमतितरलं तद्वज्जीवनम् अतिशयचपलं। क्षणमपि सज्जनं सङ्गातिरेका भवाति भवनवतराणि नौका। क्षणमपि सज्जनं सङ्गातिरेका भवाति भवनवतराणि नौका। आनन्दमानन्दं करं प्रसन्नं ज्ञानस्वरूपं निजबुधरूपम्। आनन्दमानन्दं करं प्रसन्नं ज्ञानस्वरूपं निजबुधरूपं। योगीन्द्रमिदं भवरोगवैद्यं श्रीमद्गुरुं त्वम् अहं नमामि। योगीन्द्रमिदं भवरोगवैद्यं श्रीमद्गुरुं त्वम् अहं नमामि। नलिनीदलगाता जलमतितरलं तद्वज्जीवनम् अतिशयचपलं। नलिनीदलगाता जलमतितरलं तद्वज्जीवनम् अतिशयचपलं। क्षणमपि सज्जनं सङ्गातिरेका भवाति भवनवतराणि नौका। क्षणमपि सज्जनं सङ्गातिरेका भवाति भवनवतराणि नौका। आनन्दमानन्दं करं प्रसन्नं ज्ञानस्वरूपं निजबुधरूपम्। आनन्दमानन्दं करं प्रसन्नं ज्ञानस्वरूपं निजबुधरूपम्। योगीन्द्रमिदं भवरोगवैद्यं श्रीमद्गुरुं त्वम् अहं नमामि। योगीन्द्रमिदं भवरोगवैद्यं श्रीमद्गुरुं त्वम् अहं नमामि। योगीन्द्रमिदं भवरोगवैद्यं श्रीमद्गुरुं त्वम् अहं